श्रीचन्द्रघण्टा स्तोत्रम् पिण्डज प्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्वनीं या देवी सर्वभूतेषु चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्रीशैलराजतनये चण्डमुण्डनिषूदिनी मृगेन्द्रवाहने तुभ्यं चन्द्रघण्टायै सुमङ्गलम् पंचविंशतिशालाढ्य श्रीचक्रपुरनिवासिनी बिन्दुपीठस्थिते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् राजराजेश्वरी श्रीमत् कामेश्वरकुटुम्बिनी युगनाथनते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् महाकाली महालक्ष्मी महावाणी मनोन्मणि योगनिद्रात्मके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् मन्त्रिणी दण्डनी मुख्या योगिनी गणसेविते भण्डदैत्यहरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् निशुम्भ महिषासुम्भे रक्तबीजादिमर्दिनी महामाये शिवे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् कालरात्रि महादुर्गे नारायण सहोदरी विन्ध्याद्रिवासिनी तुभ्यं चन्द्रघण्टायै सुमङ्गलम् चन्द्रलेखालसत्पाले श्रीमत्सिंहासनेश्वरी कामेश्वरी नमस्तुभ्यं चन्द्रघण्टायै सुमङ्गलम् प्रपञ्च सृष्टिरक्षादि पञ्चकार्यधुरन्धरे पञ्चप्रेतासने तुभ्यं चन्द्रघण्टायै सुमङ्गलम् मधुकैटभसंहन्त्री कदम्बवनवासिनी महेन्द्रवरदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् निगमागमसंवेद्ये श्रीदेवी ललिताम्बिके ओढ्याळपीठगते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् पुण्ड्रेक्षुखण्डकोदण्ड पुष्पकण्ठलसत्करे सदाशिवकले तुभ्यं चन्द्रघण्टायै सुमङ्गलम् कामेशभक्तमाङ्गल्य श्रीमत्त्रिपुरसुन्दरी सूर्याग्निनोन्द्रत्रिलोचनी नित्यं चन्द्रघण्टायै सुमङ्गलम् चिदग्निकुण्डलसम्भूते मूलप्रकृतिस्वरूपिणी कर्दभदीपके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् महापद्मतटवी मध्ये सदानन्दविहारिणी पाशाङ्कुशधरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् सर्वदोषप्रशमने सर्वसौभाग्यदायिनी सर्वसिद्धिप्रदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् सर्वमन्त्रात्मिके प्राज्ञे सर्वयन्त्रस्वरूपिणी सर्वतन्त्रात्मिके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् सर्वप्राणिहृदावासे सर्वशक्तिस्वरूपिणी सर्वाभीष्टप्रदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् वेदमाता महाराज्ञे लक्ष्मी वाणी वसुप्रिये त्रैलोक्यवन्दिते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् ब्रह्मोपेन्द्रसुरेन्द्रादि सम्पूज्यपदाम्बुजे सर्वायुधकरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् महाविद्या संप्रदात्री संवेद्य निज वैभवे
सर्वमुद्राकरे तुभ्यं चामुण्डायै सुमङ्गलम् एकपञ्चाशते पीठे निवासात्मविलासिनी अपारमहिमे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् तेजोमयी दयापूर्णे सच्चिदानन्दरूपिणी सर्ववर्णात्मके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् हंसारूढे चतुर्वक्त्रे ब्राह्मी रूपसमन्विते धूम्राक्षसंहन्त्रिके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्वनीं या देवी सर्वभूतेषु चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्रीशैलराजतनये चण्डमुण्डनिषूदिनी मृगेन्द्रवाहने तुभ्यं चन्द्रघण्टायै सुमङ्गलम् पञ्चविंशतिशालाढ्य श्रीचक्रपुरनिवासिनी बिन्दुपीठस्थिते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् राजराजेश्वरी श्रीमत् कामेश्वरकुटुम्बिनी युगनाथनते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् महाकाली महालक्ष्मी महावाणी मनोन्मणि योगनिद्रात्मके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् मन्त्रिणी दण्डनी मुख्या योगिनी गणसेविते भण्डदैत्यहरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् निशुम्भमहिषाशुम्भे रक्तबीजादिमर्दिनी महामाये शिवे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् कालरात्रि महादुर्गे नारायणसहोदरी विन्ध्याद्रिवासिनी तुभ्यं चन्द्रघण्टायै सुमङ्गलम् चन्द्रलेखालसत्पाले श्रीमत्सिंहासनेश्वरी कामेश्वरी नमस्तुभ्यं चन्द्रघण्टायै सुमङ्गलम् प्रपञ्चसृष्टिरक्षादि पञ्चकार्यधुरन्धरे पञ्चप्रेतासने तुभ्यं चन्द्रघण्टायै सुमङ्गलम् मधुकैटभसंहन्त्री कदम्बवनवासिनी महेन्द्रवरदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् निगमागमसंवेद्ये श्रीदेवी ललिताम्बिके ओढ्याळपीठगते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् पुण्ड्रेक्षुखण्डकोदण्ड पुष्पकण्ठलसत्करे सदाशिवकले तुभ्यं चन्द्रघण्टायै सुमङ्गलम् कामेशभक्तमाङ्गल्य श्रीमत्त्रिपुरसुन्दरी सूर्याग्निनोन्द्रत्रिलोचनी नित्यं चन्द्रघण्टायै सुमङ्गलम् चिदग्निकुण्डलसम्भूते मूलप्रकृतिस्वरूपिणी कर्दभदीपके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् महापद्मतटवी मध्ये सदानन्दविहारिणी पाशाङ्कुशधरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् सर्वदोषप्रशमने सर्वसौभाग्यदायिनी सर्वसिद्धिप्रदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् सर्वमन्त्रात्मिके प्राज्ञे सर्वयन्त्रस्वरूपिणी सर्वतन्त्रात्मिके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् सर्वप्राणिहृदावासे सर्वशक्तिस्वरूपिणी
सर्वाभीष्टप्रदे तुभ्यां चन्द्रघण्टायै सुमङ्गलं। वेदमाता महाराज्ञे लक्ष्मी वाणी वसुप्रिये त्रैलोक्यवन्दिते तुभ्यां चन्द्रघण्टायै सुमङ्गलं। ब्रह्मोपेन्द्रसुरेन्द्रादि सम्पूज्यपदाम्बुजे सर्वायुधकरे तुभ्यां चन्द्रघण्टायै सुमङ्गलं। महाविद्यासम्प्रदात्रे संवेद्य निजवैभवे सर्वमुद्राकरे तुभ्यां चामुण्डायै सुमङ्गलम्। एकपञ्चाशते पीठे निवासात्मविलासिनी अपारमहिमे तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। तेजोमयी दयापूर्णे सच्चिदानन्दरूपिणी सर्ववर्णात्मके तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। हंसारूढे चतुर्वक्त्रे ब्राह्मी रूपसमन्विते धूम्राक्षसंहन्त्रिके तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्वनीं। या देवी सर्वभूतेषु चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्रीशैलराजतनये चण्डमुण्डनिषूदिनी मृगेन्द्रवाहने तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। पञ्चविंशतिशालाढ्य श्रीचक्रपुरनिवासिनी बिन्दुपीठस्थिते तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। राजराजेश्वरी श्रीमत् कामेश्वरकुटुम्बिनी युगनाथनते तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। महाकाली महालक्ष्मी महावाणी मनोन्मणि योगनिद्रात्मके तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। मन्त्रिणी दण्डनी मुख्या योगिनी गणसेविते भण्डदैत्यहरे तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। निशुम्भमहिषाशुम्भे रक्तबीजादिमर्दिनी महामाये शिवे तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। कालरात्रि महादुर्गे नारायणसहोदरी विन्ध्याद्रिवासिनी तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। चन्द्रलेखालसत्पाले श्रीमत्सिंहासनेश्वरी कामेश्वरी नमस्तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। प्रपञ्चसृष्टिरक्षादि पञ्चकार्यधुरन्धरे पञ्चप्रेतासने तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। मधुकैटभसंहन्त्री कदम्बवनवासिनी महेन्द्रवरदे तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। निगमागमसंवेद्ये श्रीदेवी ललिताम्बिके ओढ्याळपीठगते तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। पुण्ड्रेक्षुखण्डकोदण्ड पुष्पकण्ठलसत्करे सदाशिवकले तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। कामेशभक्तमाङ्गल्य श्रीमत्त्रिपुरसुन्दरी सूर्याग्निनोन्द्रत्रिलोचनी नित्यां चन्द्रघण्टायै सुमङ्गलम्। चिदग्निकुण्डलसम्भूते मूलप्रकृतिस्वरूपिणी कर्दभदीपके तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। महापद्मतटवी मध्ये सदानन्दविहारिणी
पाशाङ्कुशधरे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् सर्वदोषप्रशमने सर्वसौभाग्यदायिने सर्वसिद्धिप्रदे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् सर्वमन्त्रात्मिके प्राज्ञे सर्वयन्त्रस्वरूपिणि सर्वतन्त्रात्मिके तुभ्यां चन्द्रघण्टायै सुमङ्गलम् सर्वप्राणिहृदावासे सर्वशक्तिस्वरूपिणि सर्वाभीष्टप्रदे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् वेदमाता महाराज्ञे लक्ष्मी वाणी वसुप्रिये त्रैलोक्यवन्दिते तुभ्यां चन्द्रघण्टायै सुमङ्गलम् ब्रह्मोपेन्द्रसुरेन्द्रादि सम्पूज्यपदाम्बुजे सर्वायुधकरे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् महाविद्यासम्प्रदात्रे संवेद्य निजवैभवे सर्वमुद्राकरे तुभ्यां चामुण्डायै सुमङ्गलम् एकपञ्चाशते पीठे निवासात्मविलासिनी अपारमहिमे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् तेजोमयी दयापूर्णे सच्चिदानन्दरूपिणी सर्ववर्णात्मके तुभ्यां चन्द्रघण्टायै सुमङ्गलम् हंसारूढे चतुर्वक्त्रे ब्राह्मी रूपसमन्विते धूम्राक्षसंहन्त्रिके तुभ्यां चन्द्रघण्टायै सुमङ्गलम् पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्वनीं या देवी सर्वभूतेषु चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः श्रीशैलराजतनये चण्डमुण्डनिषूदिनी मृगेन्द्रवाहने तुभ्यां चन्द्रघण्टायै सुमङ्गलम् पञ्चविंशतिशालाढ्य श्रीचक्रपुरनिवासिनी बिन्दुपीठस्थिते तुभ्यां चन्द्रघण्टायै सुमङ्गलम् राजराजेश्वरी श्रीमत् कामेश्वरकुटुम्बिनी युगनाथनते तुभ्यां चन्द्रघण्टायै सुमङ्गलम् महाकाली महालक्ष्मी महावाणी मनोन्मणि योगनिद्रात्मके तुभ्यां चन्द्रघण्टायै सुमङ्गलम् मन्त्रिणी दण्डनी मुख्या योगिनी गणसेविते भण्डदैत्यहरे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् निशुम्भमहिषाशुम्भे रक्तबीजादिमर्दिनी महामाये शिवे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् कालरात्रि महादुर्गे नारायण सहोदरी विन्ध्याद्रिवासिनी तुभ्यां चन्द्रघण्टायै सुमङ्गलम् चन्द्रलेखालसत्पाले श्रीमत्सिंहासनेश्वरी कामेश्वरी नमस्तुभ्यां चन्द्रघण्टायै सुमङ्गलम् प्रपञ्चसृष्टिरक्षादि पञ्चकार्यधुरन्धरे पञ्चप्रेतासने तुभ्यां चन्द्रघण्टायै सुमङ्गलम् मधुकैटभसंहन्त्री कदम्बवनवासिनी महेन्द्रवरदे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् निगमागमसंवेद्ये श्रीदेवी ललिताम्बिके ओढ्याळपीठगते तुभ्यां चन्द्रघण्टायै सुमङ्गलम् पुण्ड्रेक्षुखण्डकोदण्ड पुष्पकण्ठलसत्करे सदाशिवकले तुभ्यां
चन्द्रघण्टायै सुमङ्गलम् कामेश भक्तमाङ्गल्यो श्रीमत्त्रिपुरसुन्दरी सूर्याग्निनोन्द्रत्रिलोचनी नित्यं चन्द्रघण्टायै सुमङ्गलम् चिदग्निकुण्डलसम्भूते मूलप्रकृतिस्वरूपिणी कर्दभदीपकेतुभ्यां चन्द्रघण्टायै सुमङ्गलम् महापद्मतटवी मध्ये सदानन्दविहारिणी पाशाङ्कुशधरेतुभ्यां चन्द्रघण्टायै सुमङ्गलम् सर्वदोषप्रशमने सर्वसौभाग्यदायिनी सर्वसिद्धिप्रदेतुभ्यां चन्द्रघण्टायै सुमङ्गलम् सर्वमन्त्रात्मिके प्राज्ञे सर्वयन्त्रस्वरूपिणी सर्वतन्त्रात्मिके तुभ्यां चन्द्रघण्टायै सुमङ्गलम् सर्वप्राणिहृदावासे सर्वशक्तिस्वरूपिणी सर्वाभीष्टप्रदेतुभ्यां चन्द्रघण्टायै सुमङ्गलम् वेदमाता महाराज्ञे लक्ष्मी वाणी वसुप्रिये त्रैलोक्यवन्दिते तुभ्यां चन्द्रघण्टायै सुमङ्गलम् ब्रह्मोपेन्द्रसुरेन्द्रादि सम्पूज्यत पदाम्बुजे सर्वायुधकरे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् महाविद्यासम्प्रदात्रे संवेद्य निजवैभवे सर्वमुद्राकरे तुभ्यां चामुण्डायै सुमङ्गलम् एकपञ्चाशते पीठे निवासात्मविलासिनी अपारमहिमे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् तेजोमयी दयापूर्णे सच्चिदानन्दरूपिणी सर्ववर्णात्मके तुभ्यां चन्द्रघण्टायै सुमङ्गलम् हंसारूढे चतुर्वक्त्रे ब्राह्मी रूपसमन्विते धूम्राक्षसंहन्त्रिके तुभ्यां चन्द्रघण्टायै सुमङ्गलम् पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्वनीं या देवी सर्वभूतेषु चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः श्रीशैलराजतनये चण्डमुण्डनिषूदिनी मृगेन्द्रवाहने तुभ्यां चन्द्रघण्टायै सुमङ्गलम् पञ्चविंशतिशालाढ्य श्रीचक्रपुरनिवासिनी बिन्दुपीठस्थिते तुभ्यां चन्द्रघण्टायै सुमङ्गलम् राजराजेश्वरी श्रीमत् कामेश्वरकुटुम्बिनी युगनाथनते तुभ्यां चन्द्रघण्टायै सुमङ्गलम् महाकाली महालक्ष्मी महावाणी मनोन्मणि योगनिद्रात्मके तुभ्यां चन्द्रघण्टायै सुमङ्गलम् मन्त्रिणी दण्डनी मुख्या योगिनी गणसेविते भण्डदैत्यहरे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् निशुम्भमहिषाशुम्भे रक्तबीजादिमर्दिनी महामाये शिवे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् कालरात्रि महादुर्गे नारायण सहोदरी विन्ध्याद्रिवासिनी तुभ्यां चन्द्रघण्टायै सुमङ्गलम् चन्द्रलेखालसत्पाले श्रीमत्सिंहासनेश्वरी कामेश्वरी नमस्तुभ्यां चन्द्रघण्टायै सुमङ्गलम् प्रपञ्चसृष्टिरक्षादि पञ्चकार्यधुरन्धरे पञ्चप्रेतासने तुभ्यां चन्द्रघण्टायै सुमङ्गलम्
मधुकैटभ संहन्त्री कदम्ब वनवासिनी महेन्द्रवरदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् निगमागम संवेद्ये श्रीदेवी ललिताम्बिके ओढ्याळपीठगते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् पुण्ड्रेक्षुखण्डकोदण्ड पुष्पकण्ठलसत्करे सदाशिवकले तुभ्यं चन्द्रघण्टायै सुमङ्गलम् कामेश भक्तमाङ्गल्य श्रीमत्त्रिपुरसुन्दरी सूर्याग्निनोन्द्रत्रिलोचने नित्यं चन्द्रघण्टायै सुमङ्गलम् चिदग्निकुण्डलसम्भूते मूलप्रकृतिस्वरूपिणी कर्दभदेवके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् महापद्मतटवी मध्ये सदानन्दविहारिणी पाशाङ्कुशधरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् सर्वदोषप्रशमने सर्वसौभाग्यदायिनी सर्वसिद्धिप्रदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् सर्वमन्त्रात्मिके प्राज्ञे सर्वयन्त्रस्वरूपिणी सर्वतन्त्रात्मिके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् सर्वप्राणिहृदावासे सर्वशक्तिस्वरूपिणी सर्वाभीष्टप्रदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् वेदमाता महाराज्ञे लक्ष्मी वाणी वसुप्रिये त्रैलोक्यवन्दिते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् ब्रह्मोपेन्द्रसुरेन्द्रादि सम्पूज्यत पदाम्बुजे सर्वायुधकरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् महाविद्या सम्प्रदात्री संवेद्य निजवैभवे सर्वमुद्राकरे तुभ्यं चामुण्डायै सुमङ्गलम् एकपञ्चाशते पीठे निवासात्मविलासिनी अपारमहिमे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् तेजोमयी दयापूर्णे सच्चिदानन्दरूपिणी सर्ववर्णात्मिके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् हंसारूढे चतुर्वक्त्रे ब्राह्मी रूपसमन्विते धूम्राक्षसंहन्त्रिके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्वनीं या देवी सर्वभूतेषु चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्रीशैलराजतनये चण्डमुण्डनिषूदिनी मृगेन्द्रवाहने तुभ्यं चन्द्रघण्टायै सुमङ्गलम् पञ्चविंशतिशालाढ्य श्रीचक्रपुरनिवासिनी बिन्दुपीठस्थिते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् राजराजेश्वरी श्रीमत् कामेश्वरकुटुम्बिनी युगनाथनते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् महाकाली महालक्ष्मी महावाणी मनोन्मणि योगनिद्रात्मके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् मन्त्रिणी दण्डनी मुख्या योगिनी गणसेविते भण्डदैत्यहरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् निशुम्भमहिषाशुम्भे रक्तबीजादिमर्दिनी महामाये शिवे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् कालरात्रि महादुर्गे
नारायण सहोदरी विंध्याद्रिवासिनी तुभ्यां चंद्रघंटायै सुमंगलम् चंद्रलेखालसत्पाले श्रीमत्सिंहासनेश्वरी कामेश्वरी नमस्तुभ्यां चंद्रघंटायै सुमंगलम् प्रपंच सृष्टिरक्षादि पंचकार्यधुरंधरे पंचप्रेतासने तुभ्यां चंद्रघंटायै सुमंगलम् मधुकैटभ संहन्त्री कदम्ब वनवासिनी महेन्द्रवरदे तुभ्यां चंद्रघंटायै सुमंगलम् निगमागम संवेद्ये श्रीदेवी ललितांबिके ओढ्याळपीठगते तुभ्यां चंद्रघंटायै सुमंगलम् पुण्ड्रेक्षुखण्डकोदण्ड पुष्पकण्ठलसत्करे सदाशिवकले तुभ्यां चंद्रघंटायै सुमंगलम् कामेश भक्तमांगल्य श्रीमत्त्रिपुरसुन्दरी सूर्याग्निनोन्द्रत्रिलोचने नित्यां चंद्रघंटायै सुमंगलम् चिदग्निकुण्डलसम्भूते मूलप्रकृति स्वरूपिणी कर्दभदेवके तुभ्यां चंद्रघंटायै सुमंगलम् महापद्मतटवी मध्ये सदानंद विहारिणी पाशांकुशधरे तुभ्यां चंद्रघंटायै सुमंगलम् सर्वदोष प्रशमने सर्वसौभाग्यदायिनी सर्वसिद्धिप्रदे तुभ्यां चंद्रघंटायै सुमंगलम् सर्वमंत्रात्मिके प्राज्ञे सर्वयंत्रस्वरूपिणी सर्वतंत्रात्मिके तुभ्यां चंद्रघंटायै सुमंगलम् सर्वप्राणी हृदावासे सर्वशक्ति स्वरूपिणी सर्वाभीष्टप्रदे तुभ्यां चंद्रघंटायै सुमंगलम् वेदमाता महाराज्ञे लक्ष्मी वाणी वसुप्रिये त्रैलोक्यवंदिते तुभ्यां चंद्रघंटायै सुमंगलम् ब्रह्मोपेन्द्र सुरेन्द्रादि संपूज्य पदाम्बुजे सर्वायुधकरे तुभ्यां चंद्रघंटायै सुमंगलम् महाविद्या संप्रदात्री संवेद्य निज वैभवे सर्वमुद्राकरे तुभ्यां चामुंडायै सुमंगलम् एकपंचाशते पीठे निवासात्मविलासिनी अपार महिमे तुभ्यां चंद्रघंटायै सुमंगलम् तेजोमयी दयापूर्णे सच्चिदानंदरूपिणी सर्ववर्णात्मके तुभ्यां चंद्रघंटायै सुमंगलम् हंसारूढ़े चतुर्वक्त्रे ब्राह्मी रूप समन्विते धूम्राक्षसंहन्त्रिके तुभ्यां चंद्रघंटायै सुमंगलम् पिंडज प्रवरारूढ़ा चंद्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चंद्रघंटेति विश्रुता वंदे वांछितलाभाय चंद्रार्धकृतशेखरां सिंहारूढ़ां दशभुजां चंद्रघंटां यशस्वनीं या देवी सर्वभूतेषु चंद्रघंटारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्रीशैलराजतनये चण्डमुण्डनिषूदिनी मृगेन्द्रवाहने तुभ्यां चंद्रघंटायै सुमंगलम् पंचविंशतिशालाढ्य श्रीचक्रपुरनिवासिनी बिन्दुपीठस्थिते तुभ्यां चंद्रघंटायै सुमंगलम् राजराजेश्वरी श्रीमत् कामेश्वर कुटुंबिनी युगनाथनते तुभ्यां चंद्रघंटायै सुमंगलम् महाकाली महालक्ष्मी महावाणी मनोन्मणि
योगनिद्रात्मके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् मन्त्रिणी दण्डनी मुख्या योगिनी गणसेविते भण्डदैत्यहरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् निशुम्भ महिषासुम्भे रक्तबीजादिमर्दिनि महामाये शिवे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् कालरात्रि महादुर्गे नारायण सहोदरी विन्ध्याद्रिवासिनी तुभ्यं चन्द्रघण्टायै सुमङ्गलम् चन्द्रलेखालसत्पाले श्रीमत्सिंहासनेश्वरी कामेश्वरी नमस्तुभ्यं चन्द्रघण्टायै सुमङ्गलम् प्रपञ्चसृष्टिरक्षादि पञ्चकार्यधुरन्धरे पञ्चप्रेतासने तुभ्यं चन्द्रघण्टायै सुमङ्गलम् मधुकैटभसंहन्त्री कदम्बवनवासिनी महेन्द्रवरदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् निगमागमसंवेद्ये श्रीदेवी ललिताम्बिके ओढ्याळपीठगते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् पुण्ड्रेक्षुखण्डकोदण्ड पुष्पकण्ठलसत्करे सदाशिवकले तुभ्यं चन्द्रघण्टायै सुमङ्गलम् कामेशभक्तमाङ्गल्य श्रीमत्त्रिपुरसुन्दरी सूर्याग्निनोन्द्रत्रिलोचनी नित्यं चन्द्रघण्टायै सुमङ्गलम् चिदग्निकुण्डलसम्भूते मूलप्रकृतिस्वरूपिणी कर्दभदीपके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् महापद्मतटवी मध्ये सदानन्दविहारिणी पाशाङ्कुशधरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् सर्वदोषप्रशमने सर्वसौभाग्यदायिनी सर्वसिद्धिप्रदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् सर्वमन्त्रात्मिके प्राज्ञे सर्वयन्त्रस्वरूपिणी सर्वतन्त्रात्मिके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् सर्वप्राणिहृदावासे सर्वशक्तिस्वरूपिणी सर्वाभीष्टप्रदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् वेदमाता महाराज्ञे लक्ष्मी वाणी वसुप्रिये त्रैलोक्यवन्दिते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् ब्रह्मोपेन्द्रसुरेन्द्रादि सम्पूज्यत पदाम्बुजे सर्वायुधकरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् महाविद्यासम्प्रदात्री संवेद्य निजवैभवे सर्वमुद्राकरे तुभ्यं चामुण्डायै सुमङ्गलम् एकपञ्चाशते पीठे निवासात्मविलासिनी अपारमहिमे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् तेजोमयी दयापूर्णे सच्चिदानन्दरूपिणी सर्ववर्णात्मके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् हंसारूढे चतुर्वक्त्रे ब्राह्मी रूपसमन्विते धूम्राक्षसंहन्त्रिके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्वनीं या देवी सर्वभूतेषु चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्रीशैलराजतनये चण्डमुण्डनिषूदिनी मृगेन्द्रवाहने तुभ्यं
चन्द्रघण्टायै सुमङ्गलम् पञ्चविंशतिसालाढ्य श्रीचक्रपुरनिवासिनि बिन्दुपीठस्थिते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् राजराजेश्वरी श्रीमत् कामेश्वरकुटुम्बिनी युगनाथनते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् महाकाली महालक्ष्मी महावाणी मनोन्मणि योगनिद्रात्मके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् मन्त्रिणी दण्डनी मुख्या योगिनी गणसेविते भण्डदैत्यहरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् निशुम्भ महिषासुम्भे रक्तबीजादिमर्दिनि महामाये शिवे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् कालरात्रि महादुर्गे नारायण सहोदरी विन्ध्याद्रिवासिनी तुभ्यं चन्द्रघण्टायै सुमङ्गलम् चन्द्रलेखालसत्पाले श्रीमत्सिंहासनेश्वरी कामेश्वरी नमस्तुभ्यं चन्द्रघण्टायै सुमङ्गलम् प्रपञ्चसृष्टिरक्षादि पञ्चकार्यधुरन्धरे पञ्चप्रेतासने तुभ्यं चन्द्रघण्टायै सुमङ्गलम् मधुकैटभसंहन्त्री कदम्बवनवासिनी महेन्द्रवरदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् निगमागमसंवेद्ये श्रीदेवी ललिताम्बिके ओढ्याळपीठगते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् पुण्ड्रेक्षुखण्डकोदण्ड पुष्पकण्ठलसत्करे सदाशिवकले तुभ्यं चन्द्रघण्टायै सुमङ्गलम् कामेशभक्तमाङ्गल्य श्रीमत्त्रिपुरसुन्दरी सूर्याग्निनोन्द्रत्रिलोचनी नित्यं चन्द्रघण्टायै सुमङ्गलम् चिदग्निकुण्डलसम्भूते मूलप्रकृतिस्वरूपिणी कर्दभदेवके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् महापद्मतटवी मध्ये सदानन्दविहारिणी पाशाङ्कुशधरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् सर्वदोषप्रशमने सर्वसौभाग्यदायिनी सर्वसिद्धिप्रदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् सर्वमन्त्रात्मिके प्राज्ञे सर्वयन्त्रस्वरूपिणी सर्वतन्त्रात्मिके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् सर्वप्राणिहृदावासे सर्वशक्तिस्वरूपिणी सर्वाभीष्टप्रदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् वेदमाता महाराज्ञे लक्ष्मी वाणी वसुप्रिये त्रैलोक्यवन्दिते तुभ्यं चन्द्रघण्टायै सुमङ्गलम् ब्रह्मोपेन्द्रसुरेन्द्रादि सम्पूज्यपदाम्बुजे सर्वायुधकरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् महाविद्यासम्प्रदात्री संवेद्य निजवैभवे सर्वमुद्राकरे तुभ्यं चामुण्डायै सुमङ्गलम् एकपञ्चाशते पीठे निवासात्मविलासिनी अपारमहिमे तुभ्यं चन्द्रघण्टायै सुमङ्गलम् तेजोमयी दयापूर्णे सच्चिदानन्दरूपिणी सर्ववर्णात्मिके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् हंसारूढे चतुर्वक्त्रे ब्राह्मी रूपसमन्विते धूम्राक्षसंहन्त्रिके तुभ्यं चन्द्रघण्टायै सुमङ्गलम् पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय
चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्वनीं या देवी सर्वभूतेषु चन्द्रघण्टारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। श्रीशैलराजतनये चण्डमुण्डनिषूदिनी मृगेन्द्रवाहने तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। पञ्चविंशतिशालाढ्य श्रीचक्रपुरनिवासिनी बिन्दुपीठस्थिते तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। राजराजेश्वरी श्रीमत् कामेश्वरकुटुम्बिनी युगनाथनते तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। महाकाली महालक्ष्मी महावाणी मनोन्मणि योगनिद्रात्मके तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। मन्त्रिणी दण्डनी मुख्या योगिनी गणसेविते भण्डदैत्यहरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। निशुम्भमहिषाशुम्भे रक्तबीजादिमर्दिनि महामाये शिवे तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। कालरात्रि महादुर्गे नारायण सहोदरी विन्ध्याद्रिवासिनी तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। चन्द्रलेखालसत्पाले श्रीमत्सिंहासनेश्वरी कामेश्वरी नमस्तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। प्रपञ्चसृष्टिरक्षादि पञ्चकार्यधुरन्धरे पञ्चप्रेतासने तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। मधुकैटभसंहन्त्री कदम्बवनवासिनी महेन्द्रवरदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। निगमागमसंवेद्ये श्रीदेवी ललिताम्बिके ओढ्याळपीठगते तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। पुण्ड्रेक्षुखण्डकोदण्ड पुष्पकण्ठलसत्करे सदाशिवकले तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। कामेशभक्तमाङ्गल्य श्रीमत्त्रिपुरसुन्दरी सूर्याग्निनोन्द्रत्रिलोचनी नित्यं चन्द्रघण्टायै सुमङ्गलम्। चिदग्निकुण्डलसम्भूते मूलप्रकृतिस्वरूपिणी कर्दभदेवके तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। महापद्मतटवी मध्ये सदानन्दविहारिणी पाशाङ्कुशधरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। सर्वदोषप्रशमने सर्वसौभाग्यदायिनी सर्वसिद्धिप्रदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। सर्वमन्त्रात्मिके प्राज्ञे सर्वयन्त्रस्वरूपिणी सर्वतन्त्रात्मिके तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। सर्वप्राणिहृदावासे सर्वशक्तिस्वरूपिणी सर्वाभीष्टप्रदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। वेदमाता महाराज्ञे लक्ष्मी वाणी वसुप्रिये त्रैलोक्यवन्दिते तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। ब्रह्मोपेन्द्रसुरेन्द्रादि सम्पूज्यपदाम्बुजे सर्वायुधकरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। महाविद्यासम्प्रदात्री संवेद्य निजवैभवे सर्वमुद्राकरे तुभ्यं चामुण्डायै सुमङ्गलम्। एकपञ्चाशते पीठे निवासात्मविलासिनी अपारमहिमे तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। तेजोमयी दयापूर्णे सच्चिदानन्दरूपिणी
सर्ववर्णात्मके तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। हंसारूढे चतुर्वक्त्रे ब्राह्मी रूपसमन्विते धूम्राक्षसंहन्त्रिके तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्वनीं। या देवी सर्वभूतेषु चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्रीशैलराजतनये चण्डमुण्डनिषूदिनी मृगेन्द्रवाहने तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। पञ्चविंशतिशालाढ्य श्रीचक्रपुरनिवासिनी बिन्दुपीठस्थिते तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। राजराजेश्वरी श्रीमत् कामेश्वरकुटुम्बिनी युगनाथनते तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। महाकाली महालक्ष्मी महावाणी मनोन्मणि योगनिद्रात्मके तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। मन्त्रिणी दण्डनी मुख्या योगिनी गणसेविते भण्डदैत्यहरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। निशुम्भमहिषाशुम्भे रक्तबीजादिमर्दिनि महामाये शिवे तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। कालरात्रि महादुर्गे नारायण सहोदरी विन्ध्याद्रिवासिनी तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। चन्द्रलेखालसत्पाले श्रीमत्सिंहासनेश्वरी कामेश्वरी नमस्तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। प्रपञ्चसृष्टिरक्षादि पञ्चकार्यधुरन्धरे पञ्चप्रेतासने तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। मधुकैटभसंहन्त्री कदम्बवनवासिनी महेन्द्रवरदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। निगमागमसंवेद्ये श्रीदेवी ललिताम्बिके ओढ्याळपीठगते तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। पुण्ड्रेक्षुखण्डकोदण्ड पुष्पकण्ठलसत्करे सदाशिवकले तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। कामेशभक्तमाङ्गल्य श्रीमत्त्रिपुरसुन्दरी सूर्याग्निनोन्द्रत्रिलोचनी नित्यं चन्द्रघण्टायै सुमङ्गलम्। चिदग्निकुण्डलसम्भूते मूलप्रकृतिस्वरूपिणी कर्दभदीपके तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। महापद्मतटवी मध्ये सदानन्दविहारिणी पाशाङ्कुशधरे तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। सर्वदोषप्रशमने सर्वसौभाग्यदायिनी सर्वसिद्धिप्रदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। सर्वमन्त्रात्मिके प्राज्ञे सर्वयन्त्रस्वरूपिणी सर्वतन्त्रात्मिके तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। सर्वप्राणिहृदावासे सर्वशक्तिस्वरूपिणी सर्वाभीष्टप्रदे तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। वेदमाता महाराज्ञे लक्ष्मी वाणी वसुप्रिये त्रैलोक्यवन्दिते तुभ्यं चन्द्रघण्टायै सुमङ्गलम्। ब्रह्मोपेन्द्रसुरेन्द्रादि सम्पूज्यपदाम्बुजे
सर्वायुधकरे तुभ्यां चंद्रघंटायै सुमंगलम् महाविद्या संप्रदात्री संवेद्य निज वैभवे सर्वमुद्राकरे तुभ्यां चामुंडायै सुमंगलम् एकपंचाशते पीठे निवासात्मविलासिनी अपार महिमे तुभ्यां चंद्रघंटायै सुमंगलम् तेजोमयी दयापूर्णे सच्चिदानंदरूपिणी सर्ववर्णात्मके तुभ्यां चंद्रघंटायै सुमंगलम् हंसारूढ़े चतुर्वक्त्रे ब्राह्मी रूपसमन्विते धूम्राक्षसंहन्त्रिके तुभ्यां चंद्रघंटायै सुमंगलम् पिण्डज प्रवरारूढ़ा चंद्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चंद्रघंटेति विश्रुता वंदे वांछितलाभाय चंद्रार्धकृतशेखरां सिंहारूढ़ां दशभुजां चंद्रघंटां यशस्वनीं या देवी सर्वभूतेषु चंद्रघंटारूपेण संस्थिता नमस्तस्यै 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 नमो नमः श्रीशैलराजतनये चण्डमुण्डनिषूदिनी मृगेन्द्रवाहने तुभ्यां चंद्रघंटायै सुमंगलम् पंचविंशतिशालाढ्य श्रीचक्रपुरनिवासिनी बिन्दुपीठस्थिते तुभ्यां चंद्रघंटायै सुमंगलम् राजराजेश्वरी श्रीमत् कामेश्वर कुटुंबिनी युगनाथनते तुभ्यां चंद्रघंटायै सुमंगलम् महाकाली महालक्ष्मी महावाणी मनोन्मणि योगनिद्रात्मके तुभ्यां चंद्रघंटायै सुमंगलम् मंत्रिणी दंडनी मुख्या योगिनी गणसेविते भंडदैत्यहरे तुभ्यां चंद्रघंटायै सुमंगलम् निशुंभ महिषासुंभे रक्तबीजादिमर्दिनी महामाये शिवे तुभ्यां चंद्रघंटायै सुमंगलम् कालरात्रि महादुर्गे नारायण सहोदरी विंध्याद्रिवासिनी तुभ्यां चंद्रघंटायै सुमंगलम् चंद्रलेखालसत्पाले श्रीमत्सिंहासनेश्वरी कामेश्वरी नमस्तुभ्यां चंद्रघंटायै सुमंगलम् प्रपंच सृष्टिरक्षादि पंचकार्यधुरंधरे पंचप्रेतासने तुभ्यां चंद्रघंटायै सुमंगलम् मधुकैटभ संहन्त्री कदम्बवनवासिनी महेन्द्रवरदे तुभ्यां चंद्रघंटायै सुमंगलम् निगमागम संवेद्ये श्रीदेवी ललितांबिके ओढ्याळपीठगते तुभ्यां चंद्रघंटायै सुमंगलम् पुण्ड्रेक्षुखण्डकोदण्ड पुष्पकण्ठलसत्करे सदाशिवकले तुभ्यां चंद्रघंटायै सुमंगलम् कामेश भक्तमांगल्य श्रीमत्त्रिपुरसुन्दरी सूर्याग्निनोन्द्रत्रिलोचनी नित्यं चंद्रघंटायै सुमंगलम् चिदग्निकुण्डलसम्भूते मूलप्रकृति स्वरूपिणी कर्दभदीपके तुभ्यां चंद्रघंटायै सुमंगलम् महापद्मतटवी मध्ये सदानंद विहारिणी पाशांकुशधरे तुभ्यां चंद्रघंटायै सुमंगलम् सर्वदोष प्रशमने सर्वसौभाग्यदायिनी सर्वसिद्धिप्रदे तुभ्यां चंद्रघंटायै सुमंगलम् सर्वमंत्रात्मिके प्राज्ञे सर्वयंत्रस्वरूपिणी
सर्वतन्त्रात्मिके तुभ्यां चन्द्रघण्टायै सुमङ्गलम् सर्वप्राणि हृदावासे सर्वशक्तिस्वरूपिणि सर्वाभीष्टप्रदे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् वेदमाता महाराज्ञे लक्ष्मी वाणी वसुप्रिये त्रैलोक्यवन्दिते तुभ्यां चन्द्रघण्टायै सुमङ्गलम् ब्रह्मोपेन्द्रसुरेन्द्रादि सम्पूज्यत पदाम्बुजे सर्वायुधकरे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् महाविद्या सम्प्रदात्रे संवेद्य निजवैभवे सर्वमुद्राकरे तुभ्यां चामुण्डायै सुमङ्गलम् एकपञ्चाशते पीठे निवासात्मविलासिनी अपारमहिमे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् तेजोमयी दयापूर्णे सच्चिदानन्दरूपिणी सर्ववर्णात्मिके तुभ्यां चन्द्रघण्टायै सुमङ्गलम् हंसारूढे चतुर्वक्त्रे ब्राह्मी रूपसमन्विते धूम्राक्षसंहन्त्रिके तुभ्यां चन्द्रघण्टायै सुमङ्गलम् पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्वनीं या देवी सर्वभूतेषु चन्द्रघण्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः श्रीशैलराजतनये चण्डमुण्डनिषूदिनी मृगेन्द्रवाहने तुभ्यां चन्द्रघण्टायै सुमङ्गलम् पञ्चविंशतिशालाढ्य श्रीचक्रपुरनिवासिनी बिन्दुपीठस्थिते तुभ्यां चन्द्रघण्टायै सुमङ्गलम् राजराजेश्वरी श्रीमत् कामेश्वरकुटुम्बिनी युगनाथनते तुभ्यां चन्द्रघण्टायै सुमङ्गलम् महाकाली महालक्ष्मी महावाणी मनोन्मणि योगनिद्रात्मके तुभ्यां चन्द्रघण्टायै सुमङ्गलम् मन्त्रिणी दण्डनी मुख्या योगिनी गणसेविते भण्डदैत्यहरे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् निशुम्भ महिषासुम्भे रक्तबीजादिमर्दिनी महामाये शिवे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् कालरात्रि महादुर्गे नारायण सहोदरी विन्ध्याद्रिवासिनी तुभ्यां चन्द्रघण्टायै सुमङ्गलम् चन्द्रलेखालसत्पाले श्रीमत्सिंहासनेश्वरी कामेश्वरी नमस्तुभ्यां चन्द्रघण्टायै सुमङ्गलम् प्रपञ्च सृष्टिरक्षादि पञ्चकार्यधुरन्धरे पञ्चप्रेतासने तुभ्यां चन्द्रघण्टायै सुमङ्गलम् मधुकैटभसंहन्त्री कदम्बवनवासिनी महेन्द्रवरदे तुभ्यां चन्द्रघण्टायै सुमङ्गलम् निगमागमसंवेद्ये श्रीदेवी ललिताम्बिके ओढ्याळपीठगते तुभ्यां चन्द्रघण्टायै सुमङ्गलम् पुण्ड्रेक्षुखण्डकोदण्ड पुष्पकण्ठलसत्करे सदाशिवकले तुभ्यां चन्द्रघण्टायै सुमङ्गलम् कामेशभक्तमाङ्गल्य श्रीमत्त्रिपुरसुन्दरी सूर्याग्निनोन्द्रत्रिलोचनी नित्यं चन्द्रघण्टायै सुमङ्गलम् चिदग्निकुण्डलसम्भूते मूलप्रकृतिस्वरूपिणी
कर्दभदीपकेतुभ्यां चन्द्रघण्टायै सुमङ्गलम्। महापद्मतटवी मध्ये सदानन्दविहारिणि पाशाङ्कुशधरे तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। सर्वदोषप्रशमने सर्वसौभाग्यदायिनि सर्वसिद्धिप्रदे तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। सर्वमन्त्रात्मिके प्राज्ञे सर्वयन्त्रस्वरूपिणि सर्वतन्त्रात्मिके तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। सर्वप्राणिहृदावासे सर्वशक्तिस्वरूपिणि सर्वाभीष्टप्रदे तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। वेदमाता महाराज्ञे लक्ष्मी वाणी वसुप्रिये त्रैलोक्यवन्दिते तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। ब्रह्मोपेन्द्रसुरेन्द्रादि सम्पूज्यपदाम्बुजे सर्वायुधकरे तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। महाविद्या सम्प्रदात्रे संवेद्य निजवैभवे सर्वमुद्राकरे तुभ्यां चामुण्डायै सुमङ्गलम्। एकपञ्चाशते पीठे निवासात्मविलासिनि अपारमहिमे तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। तेजोमयी दयापूर्णे सच्चिदानन्दरूपिणि सर्ववर्णात्मिके तुभ्यां चन्द्रघण्टायै सुमङ्गलम्। हंसारूढे चतुर्वक्त्रे ब्राह्मी रूपसमन्विते धूम्राक्षसंहन्त्रिके तुभ्यां चन्द्रघण्टायै सुमङ्गलम्।